सर्वेभ्य भागवत रस रसिकेभ्य सुप्रभातम् नमांसि भूयांसि। यदा चतुर्भिः ऋषिभिः सनक सनंदर सनातन सनत कुमार आदिभिः नारदः कथितः यत् ज्ञान वैराग्ययोः कष्टं गमिष्यति भक्त्याः कृते सुखं भविष्यति तथा च अन्यत् किं भविष्यति भागवत शास्त्र पारायणेन इति अस्मिन् विषये निगदितः। प्रलयं हि गमिष्यन्ति श्रीमद्भागवत ध्वनेः कले दोषा इमे सर्वे सिंहशब्दाद्ब्रिका इव सिंहशब्दाद्ब्रिका इव। तैर कथित है नारद है, हे नारद श्रीमद भागवत ध्वने हे इमे सर्वे कले दोषाः परलयम् हि गमिष्यन्ति। निश्चयेन कलिकाले ये दोषाः वर्तन्ते ते सर्वे दोषाः श्रीमद् भागवत शास्त्रस्य ध्वनि माध्यमेन एव ध्वनि श्रवणानन्तरमेव नश्यन्ति विनश्यन्ति। यथा सिंह शब्दाद् वृका इव यथा सिंहस्य ध्वनिं श्रुत्वा सर्वे वृकाः पलायनं कुर्वन्ति धावनं कुर्वन्ति धावन्ति वा तथैव श्रीमद् भागवत शास्त्रस्य यदा ध्वनिः प्रसरिष्यति ध्वनिः गुञ्जायमानः भविष्यति तर्हि तेन ध्वनिना कलियुगस्य सर्वे दोषाः विनश्यन्ति इति नास्ति संशयः। इति अस्मिन् श्लोके श्रीमद् भागवत शास्त्रस्य महत्वं प्रतिपादितं महत्वं निगदितं ऋषिभिः। धन्यवादाः।